ओम श्री गुरुभ्यो नमः। हरि ओम। नेत्रादिन्यः देवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविंदाय नमः, विष्णवे नमः, मत्स्यधराय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, शंकरशनाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अलोकिताय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्तो भद्रपिशाचाः ये ते बालकाः ये ते श्यामविरोधेन ब्रह्मक्रमसमारभे त्वं भूः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यं ओं सत्यगुरुरेण्यं हर्पो देवस्य धीमहि धियो यो नः प्रचोदयात् त्वमापो ज्योतिरसमृतं ब्रह्मभूर्भुवः श्रीभगवताग्नेय भगवद्गीतां सवे शोभने द्वितीयमुहूर्ते श्रीमहाविष्णोराज्ञेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवार्ते श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानो व्यावहारिक चान्द्रमानेन श्रीप्लवनामसंवत्सरे शुभपक्षे शुभतिथौ शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषणविशिष्टाय अस्यां सुबन्धो यजमानस्य गोत्रस्य नाम्नस्य गौतमस्य गोपालाचरणस्य सत्यवतीनन्दस्य यामिनीनन्दस्य धामिनीनन्दस्य धनगुणमानं गौतमस्य मणिरामाचरणस्य लक्ष्मीनरसिंहानन्दस्य धनगुणमानं गौतमस्य कृष्णमाचरणस्य सूर्यमणिनन्दस्य ऐश्वर्यानन्दस्य हेमन्तनन्दस्य सहगुणमानं ब्रह्मर्षिगोत्रस्य अमरदीपनन्दस्य कल्याणीनन्दस्य अक्षितलक्ष्मीनन्दस्य ऋतिकानन्दस्य सहगुणमानं सनातनगोत्रस्य अशोकचारिणन्दस्य लक्ष्मीबाईनन्दस्य सन्तोषकुमारं ज्योतिनन्दस्य कार्तिकेयनन्दस्य भानुप्रियानन्दस्य स्वातिनन्दस्य सहकुटुम्बानां उपनयनगोत्रस्य अशोकयादवनन्दस्य रूपालिनन्दस्य कौशिकनन्दस्य तोरल्यादनं सहकुटुम्बानां सुवर्णगोत्रस्य चन्द्रमूर्तिनन्दस्य वैशालीनन्दकुटुम्बानां बालकुलगोत्रस्य वेङ्कटरमणानन्दस्य श्रीदेवीनन्दस्य साईमनस्विनं साईमनोजनं सहकुटुम्बानां श्रीशैलगोत्रस्य नारायणानन्दस्य अन्नपूर्णानन्दस्य जयन्तीनन्द कृष्णदायनं सहकुटुम्बानां बालकुलगोत्रस्य कृष्णरेड्डन्दस्य उमानन्दस्य साईकृष्णरेड्डं सहकुटुम्बानां श्रीकृष्णगोत्रस्य शरच्चन्द्रारेड्डन्दस्य सुप्रियानन्दस्य विविकानन्दस्य भगवान् रेड्डन्दस्य शोभानन्दस्य कुरुतुनगोत्रस्य हर्षवर्धनरेड्डन्दस्य मणिधरन्दस्य नरसिंहरेड्डन्दस्य उमोदिनन्दस्य सहकुटुम्बानां साङ्ख्यानगोत्रस्य श्रीशैलनन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य अनुजनन्दस्य वाल्मीकानन्दस्य श्रीकान्तनन्दस्य श्रावन्तीनन्दस्य सहस्रनन्दस्य सहकुटुम्बानां कश्यपगोत्रस्य मुकेश जयनन्दस्य सोनीनन्दस्य विकासवन्त अभिषेकं सहकुटुम्बानां जयकुणगोत्रस्य महिपालरेड्डन्दस्य मञ्जुलानन्दस्य यशवन्तरेड्डन्दस्य कवितानन्दस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोचरणन्दस्य सुजातानन्दस्य कृष्णानन्दस्य बालजीवेङ्कटनन्दस्य सहकुटुम्बानां धार्मिकगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां अपवनसगोत्रस्य वंशीकृष्णनन्दस्य हिमदनन्दस्य सहकुटुम्बानां वैद्युतिमहागोत्रस्य विजयकुमारनन्दस्य कल्याणीनन्दस्य विष्णुवर्धिकानन्दस्य जीवनसूर्यानन्दस्य सहकुटुम्बानां उपरिशेत्रगोत्रस्य विकासनन्दस्य पावनीनन्दस्य लक्ष्मीनन्दस्य वैभवनं सहकुटुम्बानां नक्षत्रगोत्रस्य भावशङ्करनन्दस्य वेदनानन्दस्य रविआनन्दस्य हरीशनन्दस्य सहकुटुम्बानां मेघुलपालगोत्रस्य मल्लेशनन्दस्य नागमणिनन्दस्य परमेश्वरसाहित्यनन्दस्य माधवनं सहकुटुम्बानां विफलगोत्रस्य नागवेङ्कटसन्दीपनन्दस्य मौलिकानन्दस्य ज्ञानचैतन्यानन्दस्य वेङ्कटरामानन्दस्य श्यामराणं सहकुटुम्बानां शनकरगोत्रस्य नरेशनन्दस्य नागराहिनन्दस्य मनेश्वरं कार्तिकस्य मल्लिकास्य मनम्मानं सहकुटुम्बानां वैडिपालगोत्रस्य बाबुराणस्य शिवकुमारस्य कृष्णकिरणनन्दस्य विनयकार्तिकस्य दीप्तिमाधवस्य कियानन्दस्य रोहितनं सहकुटुम्बानां
वसुपनिलभद्रस्य सत्यनं चन्द्रकरणं नवीनकुमारं सुनीतनं सहस्रं लक्ष्मीनं सहकुटुम्बानां ज्ञानपुरभद्रस्य मोहनरेड्डस्य वाणिनं ऋषिकेशं सहकुटुम्बानां तेलुगुनाभद्रस्य वेणुगोपालरेड्डस्य उमादेवीनन्दस्य हर्षवर्धनरेड्डस्य हरिवर्धनरेड्डस्य सहकुटुम्बानां पशुपनिलभद्रस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सौर्यतेजनन्दस्य सुब्बारानन्दस्य वेङ्कटरमणानन्दस्य सहकुटुम्बानां भारतवतिभद्रस्य हरिरामनन्दस्य शेषुनन्दस्य वेङ्कटश्रीकान्तस्य सहकुटुम्बानां कमलिदेवतस्य नगेन्द्रगौडनन्दस्य अनितानन्दस्य शशिधरगौडनन्दस्य सतीशगौडनन्दस्य सुचरितानन्दस्य आदित्यगौडनन्दस्य कृतिकानन्दस्य विनयकुमारगौडं अवन्तिकानं सहकुटुम्बानां कमलिदेवतस्य श्रीधरगौडनन्दस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसाईगौडनन्दस्य काव्यानं सहकुटुम्बानां कमलिदेवतस्य नागभूषणगौडनन्दस्य स्वरूपिणन्दस्य साहित्यजगौड सङ्गीतनं सहकुटुम्बानां जगदाभगवतस्य वेङ्कटरमणमूर्तिनन्दस्य शरणनन्दस्य फल्गुणं सहकुटुम्बानां रामानुजवत्रस्य सन्दीपनन्दस्य श्रावणं श्रेयांतनं सहकुटुम्बानां बाष्परमणेश्वरस्य नागराजनन्दस्य श्रीलतानं शिवकुमारं आकाङ्क्षानं सहकुटुम्बानां रविकुलवत्रस्य चन्द्रमौळिनन्दस्य वकुलादेवीनन्दस्य पृथ्वीनन्दस्य लक्ष्मणस्य निर्वीणं सहकुटुम्बानां नागस्य गोत्रस्य शान्तस्वरूपपात्राणन्दस्य प्रवरणमयानं सहकुटुम्बानां मिथुनपुरगोत्रस्य ईश्वररावणन्दस्य सत्यवदनस्य लोकेश नन्दितानस्य गुरुचरणन्दस्य निखिलानं किशोरनन्दस्य श्रीलतानन्दस्य निखिलानन्दस्य निखिलानन्दस्य गान्धीनन्दस्य नीतुननिधिश्रीनं सहकुटुम्बानां मातृस्वरस्य सूर्यनारायणमूर्तिनं करुणाश्रीनं सहकुटुम्बानां कमलवत्रस्य कनकराजनन्दस्य सीतानन्दस्य ऋतुघ्नं सैरक्षितानं सहकुटुम्बानां उपनैरगोत्रस्य शिवशङ्कररेड्डस्य जोषणं सहितनं तदुरणं सहकुटुम्बानां उप्पुनीलगोत्रस्य शिवशङ्कररेड्डस्य ज्योष्ठानन्दस्य सहिष्ठानं तदुरणं सहकुटुम्बानां जिनगरगोत्रस्य मोहनकुमाररेड्डस्य भद्रावतिग्रन्थनं चालनं सहकुटुम्बानां वसिष्ठमहाराजगोत्रस्य कुमाररेड्डस्य प्रियांकानन्दस्य दीक्षितानन्दस्य जयरामनं सहकुटुम्बानां दक्षिणमहामृगोत्रस्य शङ्करवंशस्य लक्ष्मीदेवनन्दस्य मनोहरनन्दस्य भारतीयजनन्दस्य मिहिरानन्दस्य गौतमं सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतानन्दं चवानन्दं सम्मेतानं चरितानं सहकुटुम्बानां वार्धनशगोत्रस्य साम्बशैलीपट्टनस्य शैलजानन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य प्रभादेवीनन्दस्य सहकुटुम्बानां वसिष्ठमहाराजगोत्रस्य सहिदिनेशनन्दस्य श्रावणीनन्दस्य श्रीहान्नं सहकुटुम्बानां आर्कणेश्वरस्य राममोहनरावणस्य रेणुकानं साईकृष्णं प्रीतिनं सहकुटुम्बानां चन्द्रगुणगोत्रस्य सन्तोषकुमारं रजितानन्दस्य वेङ्कटरमणं सहकुटुम्बानां गौतमगोत्रस्य पट्टाभि रामाचरणन्दस्य माधवेनं सहकुटुम्बानां भार्गवगोत्रस्य रविचन्द्रानन्दस्य रामलीलानं सहकुटुम्बानां आर्द्रेशगोत्रस्य एयं ममतिनन्दस्य लक्ष्मीदेव्यां लक्ष्मीव्याख्यानं सहकुटुम्बानां आर्द्रेशगोत्रस्य एयं ममतिनन्दस्य लक्ष्मीदेव्यां लक्ष्मीव्याख्यानं सहकुटुम्बानां निर्गोत्रस्य रवीन्द्रनाथरेड्डं सुभाषनिहारिकारेड्डस्य कार्तिकरेड्डस्य रामसुब्बाराव नागलक्ष्मणं सहकुटुम्बानां कश्यपरिष्गोत्रस्य अनुदान्तविशनं सहकुटुम्बानां कश्यपरिष्गोत्रस्य प्रवीणकुमारनन्दस्य उमानन्दस्य ऋत्विकनन्दस्य मानसेनं सहकुटुम्बानां चिम्मेडगोत्रस्य सरोजिनीबाईनन्दस्य भाग्यानन्दस्य श्रीनिवासं कवितानं सिद्धार्थनं सहस्रनं सहकुटुम्बानां सोमराजगोत्रस्य इंदिराबाईनन्दस्य मोहन शिवकुमारं श्रुतिनं अभिषेकं सहकुटुम्बानां मुनिगोत्रस्य राजेन्द्रनन्दस्य निर्वाणनितेशं गणेशं सहकुटुम्बानां कुलसारगोत्रस्य अभिषेकनन्दस्य रेणुकानन्दस्य अतिथ्रीनन्दस्य रियासं सहकुटुम्बानां भारद्वाजगोत्रस्य दत्तुषानन्दस्य उमानन्दस्य विनायकं सहकुटुम्बानां मार्कण्डेयगोत्रस्य साईनाथस्य श्रीकान्तनन्दस्य महेश्वरनं अक्षितं महाराष्ट्रं सहकुटुम्बानां सौदरगोत्रस्य विश्वनाथ प्रताप यादवनन्दस्य सुगुणानन्दस्य श्रेयांशधनं सिद्धीक्षयधनं सहकुटुम्बानां पद्मरेड्डिगोत्रस्य अशोककुमारं शरदनन्दस्य हरेशनन्दस्य विक्टोरियानन्दस्य दियानन्दस्य स्निग्धानन्दस्य सहकुटुम्बानां
पांडुरभद्रस्य बालकृष्णनन्दस्य इंदिरानन्दस्य निरजनन्दस्य तेजस्वीनन्दस्य मेजस्वीनन्दस्य देवांशनन्दस्य सहकुटुम्बानां वडगरुष्गोत्रस्य सत्यवती देवी नन्दस्य फणिकुमार नन्दस्य श्री गौरी नन्दस्य निष्कर नन्दस्य अर्जुन नन्दस्य पार्थसारथ नन्दस्य रम्यस्वाति नन्दस्य श्रीरामन सहकुटुम्बानां सुगर्णपुत्रस्य दयानन्दस्य नन्दस्य वरलक्ष्मी नन्दस्य वाणेश्वरनन्दन नन्दस्य नागराजयोधनं सहकुटुम्बानां पुरमालपुत्रस्य रोशन नन्दस्य हिन्दू नन्दस्य अक्षतनं निष्ठानं सहकुटुम्बानां कन्नुकुलपुत्रस्य साईकिरण नन्दस्य प्रतिभान षण्मुखनन्दनं सहकुटुम्बानां पुत्रपुत्रस्य नरसिंहनाम्यस्य विजयलक्ष्मणं चन्द्रशेखरस्य लतानाम्यस्य सहकुटुम्बानां पुत्रपुत्रस्य गीताश्रीनाम्यस्य राजचन्द्रहासनस्य पुनरावनं सहकुटुम्बानां भारद्वाजपुत्रस्य रतनबालनस्य सन्ध्यारण्यस्य ऐश्वर्यमर्षितनं कार्तिकराजनं सहकुटुम्बानां जमदग्निपुत्रस्य शङ्कररावनस्य जमदग्निपुत्रस्य शङ्कररावनस्य शोभाराणीनन्दस्य शिवकुमारनस्य राधिकानन्दस्य गायत्रीनन्दस्य महेश्वरं श्रियानन्दस्य सहकुटुम्बानां कौंडिन्यवर्गस्य जयरामगौडनन्दस्य राणीनन्दस्य अरुणकुमारं निकितानन्दस्य हर्षवर्धनं सहकुटुम्बानां चन्द्रपालपुत्रस्य हरिप्रसाद रेड्डनन्दस्य ज्योतिनदितेन्द्र रेड्डनन्दस्य विजयप्रसाद रेड्डन सहकुटुम्बानां परशुरामपुत्रस्य जयकुमारनन्दस्य लतादेवीनन्दस्य सावित्रीनन्दस्य हरिनन्दस्य सहकुटुम्बानां कौंडिन्यवर्गस्य वासुनन्दस्य काव्यनन्दस्य रामेण महेश्वरं सहकुटुम्बानां वारष्ठवर्धस्य हनुमन्तनन्दस्य लक्ष्मीनन्दस्य पार्थानन्दस्य स्वातिनन्दस्य माहितीनं सहकुटुम्बानां सनातनवर्धस्य रविशरणन्दस्य लावण्यनन्दस्य दीपकनन्दस्य पवनं तिरुशरणं सहकुटुम्बानां सनातनवर्धस्य लोकस्नन्दस्य अरुणनन्दस्य वेदननन्दयमानं सहकुटुम्बानां नवनलवर्धस्य कोटेश्वररावनन्दस्य देशनन्दस्य वेङ्कटशयनं सज्जितं सहकुटुम्बानां गारिवर्धस्य सञ्जयानन्दस्य रविनन्दस्य भास्करं सहकुटुम्बानां पालकैवर्धस्य सोमयानन्दस्य रूपादेवीनन्दस्य शिरान्यानन्दस्य लितेशानन्दस्य लिंगेशनं सहकुटुम्बानां सोमभद्रस्य साईकृष्णनन्दस्य हेमातनं शैलजनं पद्मनं सहकुटुम्बानां मुद्रपालवर्धस्य सुधाकरेटं सरोजनन्दस्य वंशीकृष्णं सहदीयं सरादेवस्य मधुसूदनं सहकुटुम्बानां टङ्गुटूर्भद्रस्य वरुणकुमारिटं पुष्पं कन्याहस्तं मदनमोहनरेड्डं श्रीलक्ष्मीदेवनं सहकुटुम्बानां कौंडिन्यवर्गस्य धनचक्रगौडनन्दस्य राजेश्वरीनन्दस्य हर्षवर्धनगौडस्य सहकुटुम्बानां सनातनवर्धस्य सिद्धार्थनन्दस्य प्रियदर्शिनन्दस्य शोभाराणीनन्दस्य सहकुटुम्बानां मधुरानवर्धस्य रामगोपालरेड्डनन्दस्य श्रावणनन्दस्य गोवर्धनरेड्डनन्दस्य विजयलक्ष्मणं सहकुटुम्बानां आर्कण्डेयवर्धस्य वेणुगोपालनन्दस्य वाणेश्वरनन्दस्य वेणुकरं प्रदर्शनं सहकुटुम्बानां कौनलभद्रस्य अच्युतरेड्डनन्दस्य पद्मनन्दस्य आयश्वरीं नम्रतनं सहकुटुम्बानां जगपालभद्रस्य रविशङ्करं रजनीनन्दस्य महेश्वरं विजयलक्ष्मणं सहकुटुम्बानां वसिष्ठभद्रस्य विश्वनाथरवीन्द्रनन्दस्य रमानन्दजनं सहकुटुम्बानां भारतभद्रस्य मधुनारायणस्य निखिलानं सहकुटुम्बानां काशकभद्रस्य रमादेवीनन्दस्य मनोजनं सूर्यरामनन्दस्य सहकुटुम्बानां कौंडिन्यवर्धस्य श्रीहरिहर भास्कर पल्लंराशमानन्दस्य मीनाक्षीदेवीनं तेजस्विनं सहकुटुम्बानां टङ्गुडोलभद्रस्य सन्तोषरेड्डं कुशलशीलं हंसरेड्डं प्रचेतरेड्डं सहकुटुम्बानां कौंडिन्यवर्धस्य वासुगौडनन्दस्य काव्यनन्दस्य रामेणं यशस्विनं सहकुटुम्बानां टङ्गुडोलभद्रस्य सन्तोषरेड्डन्यस्य उषश्रीनन्दस्य हंसिनीरेड्डं प्रचेतरेड्डं सहकुटुम्बानां कौंडिन्यवर्धस्य वासुगौडनन्दस्य साईज्योतिनन्दस्य दीपनिकुटं दक्षिणं सावित्रिणं सहकुटुम्बानां मुनुगोलभद्रस्य वीरप्रवीणरेड्डं चैतन्यनन्दस्य आदर्शं दिवानं सहकुटुम्बानां मुनुगोलभद्रस्य वीरप्रवीणरेड्डं चैतन्यनन्दस्य
शिवगोत्रस्य सेंथिल कुमारस्य चेल्लानंद सूर्यकुमारं कार्तिकेयनं सहकुटुम्बानां नागेन्द्र महागोत्रस्य रजत कुमारस्य मनीषानं श्रींकरानस्य आदित्यनस्य देवकानं दीर्घं द्रोणं गौतम कुमारं सहकुटुम्बानां गौतम सुभद्रस्य फणिकुमारस्य सौजन्यनस्य वेंकटनागरस्य सहकुटुम्बानां सूर्यकुलगोत्रस्य राजेन्द्रनस्य सुरेखनस्य शिवरामकृष्णप्रसन्नस्य बालाजीप्रसन्न कलावतनं सहकुटुम्बानां मनोदेवद्रस्य वीरवेंकटसत्यनारायणवर्मणस्य वारिणस्य सुधन्वर्मणस्य लक्ष्मीश्रुतिनां मयनं ऋषीणां सहकुटुम्बानां वसिष्ठगोत्रस्य वेंकट सोमराजुनं शिल्पान् ध्यानं अर्जुनं सहकुटुम्बानां श्रीवत्सगोत्रस्य जगन्मोहनरावणस्य भावनां साईमनसनस्य भारतनं सहकुटुम्बानां राजनगोत्रस्य श्रीकल्याणस्य सुधारायणस्य श्री वैष्णवनं सहकुटुम्बानां रेणुलगोत्रस्य अश्वत्यस्य पावरनाम्यस्य टीम श्रेयांश सहकुटुम्बानां वेदलगोत्रस्य राकेशं सहकुटुम्बानां कोणालगोत्रस्य दुर्गाप्रसन्नं सुब्बलक्ष्मी लक्ष्मीवेंकटसाईकुमारं चान्दिका गौरप्रियं सहकुटुम्बानां सुवर्णसगोत्रस्य अग्निमैत्रनाम्यस्य श्रुतिनाम्यस्य आरुष्टाम्यस्य ज्ञानेश्वरं रत्नमारणं सहकुटुम्बानां परिगोत्रस्य अरुणकुमारनाम्यस्य बबीतानां गुणाद्यानां गुणवर्धनं सहकुटुम्बानां परिगोत्रस्य अनिलकुमारं सत्यसुतं सुदीक्षणं सुवंशिकां चन्द्रकलां सहकुटुम्बानां तिरुमलगोत्रस्य मोहनरेड्डं सुजितानाम्यस्य श्री लवलेखनाम्यस्य श्री लक्ष्मणं राजारेड्डं सहकुटुम्बानां कमण्डलगोत्रस्य रघुगुणम्यस्य मंगमानं साईराम गुणाधरस्य सहकुटुम्बानां श्रीसुतगोत्रस्य वेंकटगुरुचरण कार्तिकनाम्यस्य मधुरिमानाम्यस्य साहित्यनाम्यस्य श्रीनिवाससत्यवदनं सहकुटुम्बानां कापरवेंगोत्रस्य राधेनाम्यस्य अंजम्मानाम्यस्य कृष्णानंदस्य गंगाभट्टानंस्य श्रीकांतानंस्य माणिकं ज्योत्सनं सहकुटुम्बानां पचिकामगोत्रस्य राधाकृष्णानंस्य ममतानंस्य श्रेयानंदस्य मुकुंदराम अनुराधानं सहकुटुम्बानां कौंडिन्यगोत्रस्य श्रीनिवासराजनाम्यस्य कृष्णकुमारनाम्यस्य ऋषिकेशनाम्यस्य श्रीलक्ष्मीनाम्यस्य नवीनाम्यस्य अवैदिनीनं सहकुटुम्बानां वेसलगोत्रस्य चन्द्रशेखररेड्डन्यस्य माधुरीनाम्यस्य साईकृष्णरेड्डन्यस्य वज्रमानं सहकुटुम्बानां तारदेगलगोत्रस्य मुल्लयनाम्यस्य हेमलतानाम्यस्य सिद्धराजसजीन्द्रनाम्यस्य भार्गवीनाम्यस्य चारुहाश्रीनाम्यस्य सूर्यतेजनाम्यस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य श्रीधरगौडन्यस्य रजितानाम्यस्य हर्षवर्धनाम्यस्य परिणयनं सहकुटुम्बानां यदिशेट्लगोत्रस्य प्रभाकररेड्डन्यस्य वाणीश्रीनाम्यस्य नाग ईश्वररेड्डं सहकुटुम्बानां मरागुलगोत्रस्य विजयकुमारनाम्यस्य नागलक्ष्मी दुर्गेशकुमारनाम्यस्य अनुषानाम्यस्य सानुनं श्रेयानं साईकिरणं राजेश्वरं सहकुटुम्बानां गुण्डकगोत्रस्य नागराजनाम्यस्य कृष्णवीरनाम्यस्य विजयनाम्यस्य कीर्तनं नवरामनं सहकुटुम्बानां क्रीडाजगोत्रस्य श्रीनिवासरावणस्य धनलक्ष्मीनाम्यस्य आदित्यनाम्यस्य पार्थसारथनं सहकुटुम्बानां कौंडिन्यगोत्रस्य श्रीनाम्यस्य श्रीकरणं देरनं चन्द्रनं सहकुटुम्बानां लक्ष्मीगोत्रस्य विजयगोपालनाम्यस्य कुमारनाम्यस्य नक्षत्राणाम्यस्य लासिनविद्यान्त्यस्य सहकुटुम्बानां नागभूषणान्यस्य ललितानाम्यस्य वीरेन्द्रनाम्यस्य सुमश्रीनाम्यस्य आश्रितनाम्यस्य अनीशान्यस्य आद्यानाम्यस्य ज्ञानशं सहकुटुम्बानां योगगोत्रस्य कुमारबाबुनाम्यस्य प्रशान्तिनां यदुपतिकुमारनाम्यस्य वेंकटरामनाम्यस्य आनन्दमानं सहकुटुम्बानां संगमगोत्रस्य मंसोदनाम्यस्य पद्मावतिनाम्यस्य हरिप्रसादनाम्यस्य मञ्जुनानाम्यस्य गगनानाम्यस्य चन्द्रप्रकाशं दुर्गप्रियं देवेशानं सहकुटुम्बानां परिपालगोत्रस्य अमरेन्द्ररेड्डन्यस्य लिङ्गरेड्डन्यस्य वसुमतीनाम्यस्य विजयभास्करेड्डन्यस्य हरिप्रियानं तन्वीरेड्डं मन्दिरेड्डं सहकुटुम्बानां यदिशेट्लगोत्रस्य अरुणकुमारनाम्यस्य माधवेन चिन्मयलिङ्गन्नं सुभद्रेणं सहकुटुम्बानां
कागदरगोत्रस्य लिङ्गन्नस्य लावलिन्न सञ्जनं मरिहासं सहगुणं चण्डेश्वरगोत्रस्य विवेकानन्दं नीलोत्तमं विक्रान्तं पद्मनं मनस्विनं मर्षन्तं सहगुणं मानं वेणुगोत्रस्य माधवेनन्दस्य सहगुणं मानं कलाडगोत्रस्य शेखरं तरडकं तीक्षणं सहगुणं मानं कपिलमहर्षिगोत्रस्य राजेश्वरन्दस्य पुष्पानन्दस्य अभिषेकं सुचित्रेनं सहगुणं मानं आत्रेयगोत्रस्य वेंकट गोपाल विश्वमूर्तिनं दत्तवारणस्य वेंकट सूर्य अक्षरांशुपर्णस्य लीलागत्रेनं सहगुणमानं मार्कण्डेयगोत्रस्य श्रीनिवासस्य मालत्रं लक्ष्मीकानं विभीषण विद्यीकानं सहगुणमानं वसुदेवगोत्रस्य साईनाथनस्य माधवेनं सहगुणमानं कलांशगोत्रस्य धर्मेन्द्रनाथस्य शोभानन्दस्य हर्षधनस्य राधिकानं सहगुणमानं पैलिपालगोत्रस्य वरसाईकृष्णानन्दस्य वेंकटरमणस्य दुर्गलक्ष्मीनन्दस्य मणिकण्ठनन्दस्य नागरत्नं सहगुणमानं भार्गवऋषिगोत्रस्य वंशीयकृष्णं ललितं सहगुणमानं काशकगोत्रस्य वट्टाभिरामानन्दस्य बालसरस्वतीनन्दस्य रविकुमारनन्दस्य लक्ष्मणमादित्यनन्दं सहगुणमानं वेदिलगोत्रस्य विष्णुनन्दस्य ललितनन्दस्य वरुणकुमारं तरुणं च मन्दिरं सहगुणमानं लक्ष्मीगोत्रस्य सुब्रह्मण्यं नन्दनं सहगुणमानं विनायकगोत्रस्य श्रीनिवासं विजयनं मधुसूदनं सहगुणमानं चण्डीश्वरगोत्रस्य अश्वत्थानस्य प्रेमलतानन्दस्य सुब्रह्मण्यनन्दस्य पल्लवीनन्दस्य नव्यश्रीनं साईचरणं सहगुणमानं विनायकगोत्रस्य श्रीनिवासं जग्यानन्दं अर्जुनं वरदेवं सहगुणं चण्डेश्वरगोत्रस्य अशोकनन्दस्य प्रेमलतनं राहुलं दाकेशनन्दस्य श्यामरावनन्दस्य निर्मलाकुमारनं दिवाकरं मणिकरं सहगुणं कपिलगोत्रस्य अनन्तकुमारं सुवर्णं कार्तिकं सहगुणमानं कुमुदगोत्रस्य कृष्णयानन्दस्य निर्मलानं शिवानन्दं सहगुणमानं मातृगोत्रस्य आदित्यानन्दस्य निहारिकनं सहगुणमानं देवगोत्रस्य त्रिविरेणं दशलक्ष्मी जयशरणन्दस्य सहगुणसुरुलगोत्रस्य महेन्द्रयादनन्दस्य कुमारनं ज्ञानं सायशरणं मनुष्यं मल्लिकार्जुनं सहगुणमानं सहगुणमानं कौशिकगोत्रस्य लोककुमारं सङ्गीतकुमारनन्दस्य हिमनं दिगांशनं सहगुणमानं देवचगोत्रस्य सूर्यकुमारनन्दस्य सूर्यकुमारं मुषानं मुषानं महाजनं सन्दीपं सहगुणमानं श्रीधनाद्रगोत्रस्य बालयनन्दस्य जनाबाबुनन्दस्य आनन्दनन्दस्य सौजन्यनन्दस्य कनश्रीलक्ष्मणं नमिका श्रीलक्ष्मणं सहगुणं वेदगोत्रस्य रामकृष्णनन्दस्य श्रीधरलक्ष्मणं श्रीलक्ष्मणं मनपुराणं सहगुणमानं आर्यकुमारगोत्रस्य वेङ्कटस्वामिनाम्यस्य पद्मनाभं नित्यस्य माहितीमानं निगमनं सहगुणमानं अनन्तगोत्रस्य रतनाम्यस्य राजेश्वरं सहगुणमानं अक्षितगोत्रस्य नरसिंहनाम्यस्य स्वप्नानाम्यस्य लक्ष्मीकान्ताम्यस्य हेमन्द्रलक्ष्मीसाई लक्ष्मणं साईशरदनं सहगुणमानं कनादगोत्रस्य बालयनन्दस्य जनाबाबुनन्दस्य आनन्दनन्दस्य सौजन्यनन्दस्य तनुश्रीलक्ष्मणं नौमिकश्रीलक्ष्मणं सहगुणं वेदिरेगोत्रस्य वेङ्कटशटं श्रीदेवनन्दस्य मन्वितनं सहगुणमानं रेसल्लगोत्रस्य राघवेश्वरानन्दस्य रमादेवीनन्दस्य रविकृष्णं दयादेवं धर्मीनागसाईशनं सहगुणमानं नमञ्चकुलगोत्रस्य वेणुमाधनन्दस्य मोहिनीचन्द्र नित्यसहस्रं जन्तुसहस्रं सहगुणं मनोजगोत्रस्य श्रीनिवासं मन्ननं सैविष्णं मन्ननं सहगुणमानं गतविश्वस्य निखिलं मनुजनं सहगुणमानं कालपलगोत्रस्य महेन्द्रेण गीतं ऋषिकीर्णं सहगुणं चण्डोजगोत्रस्य रविनन्दस्य राधिकानन्दस्य अभिनाशनन्दस्य वीरस्वरं लक्ष्मीनं सहगुणमानं शिवगोत्रस्य शङ्करं चैतन्य ओंकारं शिवनं सहगुणमानं कुनिकरगोत्रस्य वेंकटनारायण श्रीसंत निद्राश्रीनं मोहिनं सहगुणमानं पैलिपालगोत्रस्य कोटवीर वेङ्कटसत्यनारायणस्य श्रीलक्ष्मणस्य साई दुर्गा प्रसादनन्दस्य वेङ्कटतेजनं सहगुणमानं नागेश्वरगोत्रस्य श्रीनिवासनन्दस्य स्वातिराणीनन्दस्य ऋषिकानं हर्षिकानं सहगुणं सत्यकरं विश्वगोत्रस्य पंचकानन्दस्य नागरेकानं देवकांशनं पाण्डुनं भाग्यमानं सहगुणं अक्षन्द्रगोत्रस्य भिक्षुपतिनन्दस्य सत्यमानं श्यामकुमारं राजकुमारं स्वातिनं सहगुणमानं गायत्रीगोत्रस्य श्रीनिवासनन्दस्य वसन्ताय निहितं नितिनसेनं सहगुणमानं गणापुरगोत्रस्य सायुनन्दस्य लक्ष्मीनन्दस्य
हेमन्ताक्षप्रसादनन्देश नन्दिनी साईगिरिजन संगीतं जयब्रह्मणं गोविन्दवन्द्रस्य पारिजातनन्देश वेङ्कटेशनन्देश मन्दिरम् अक्षरदर्शनं जयब्रह्मणं पशुलवन्द्रस्य सत्यानन्दस्य नागचन्द्रानन्दस्य निखिलं जयब्रह्मणं नन्दिनीवन्द्रस्य वेङ्कटेशमन्दिरम् अजयेन्द्र कृष्णकुमारं विष्णुदेवकार्तिकं जयब्रह्मणं कौलिवन्द्रस्य प्रदीपनन्दस्य पद्मावतनन्दस्य वासन्तनन्दस्य बालमहेशनन्दस्य जयब्रह्मणं श्री भगवद्गीता नमोऽर्पितं प्रायसंयन्त्रे देवी पुष्पदेवता पूजाय करिष्यामि ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणमस्तं देवार्चनं ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नकृतसिंहासनार्थं मध्यदानं समर्पयामि पादयोः पाद्यं समर्पयामि अखिलानं यज्ञोपेतं परमं पवित्रं ददापतेर्य सहनं प्रस्तारातु आयुष्मव्यं प्रथमं दुर्गं विघ्नं वेदं मनुष्य यज्ञोपेतार्थम् अखिलमर्पयाम्यं श्रीमात्रे नमः अलङ्करणार्थं पुष्पं समर्पयाम्यं श्रीमात्रे नानाविधप्रबलपत्रं पूजां करिष्ये ॐ ॐ ॐ जातवेदस्य सनवान् असममरापि यतोऽनुदहाति वेदः सनातनवेदः दुर्गान् विश्वा नावे वसुन्दरयज्ञेदामज्ञवर्णान्तपदाचरन्तीं वैरोचनीं कर्मवलें दृष्ट्वां दुर्गां देवीं धरणमहं प्रपद्येतरदितरमेणवा क्षेत्रं कारयानव्य अस्मां स्वस्तिविरति दुर्गा निविस्वा पोस्तपदिवि स्वाहोदान पूर्वे भवा भोगाय तनयो विश्वानिनो दुर्गा जातवेदस्सिन्दन्ननाभ गिरिजादिपरिशे अग्ने अग्निवन्मनदा गुणानो अस्माकं भूतविदा तनूनां रुदनाय तगुन्दानानमुग्रमग्निगुम्भवेम परमात् सहस्रादु सनाः परुजगति दुर्गानि विस्वाक्षामध्येव अधिदिदात्यग्निः प्रत्यादिगमेभ्य अद्वरेदना च होदानव्यचतत्वे पञ्चाग्ने धर्मं विप्रियस्वा अभ्यर्थ्यतोपगमाय दृष्ट्वा गोभिर्दृष्टमय्योनिर्दिन्दवेन्द्र विष्णु अनुदञ्जनेमनागस्य पृष्ठमहितं वदानो वैष्णवीं लोकं इहमालयन्ताङ्गात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् शान्ति ॐ केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः हरिकमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेताय नमः पद्मनाभाय नमः दामोदराय नमः शंकरधनाय नमः वासुदेवाय नमः प्रज्वलनाय नमः अनुरुद्धाय नमः रुद्रवर्धमाय नमः अदोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः श्रीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजां समर्पयामि
पुष्पाक्षतानि समर्पयामि कर्पूरनीराजनम् मंत्रपुष्पं राजाधिराजाय तदय वाहिने नमो वयं वै श्रवणाय कुर्महे तमेन्द्रामाङ्कामगामाय मष्टं गामेश्वरवै श्रवणोद्राजो कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोतमः अन्तःसर्वभूतेषु गुहायां विश्वमतिषु ॐ यज्ञस्थं वयत्कारस्थमिन्द्रस्थं रुद्रस्थं विष्णुस्थं ब्रह्मस्थं प्रजापति लवापोज्यतिरसन्मतं ब्रह्मभूर्भुवस्वरं निदानसर्वविद्यानाम् ईश्वरसर्वभूतानां ब्रह्माधिपति ब्रह्माणोऽधिपति ब्रह्मा शिवो मे अस्तु तदा शिवं वेदस्वरविद्या मन्त्रपुष्पं प्रदक्षिणनमस्कार साष्टाङ्गनमस्कार अपराधनमस्कार क्रियानमस्कार मन्त्रया क्रियाहीनं भक्तिहीनं परमेश्वरं या देवी हरे बोधरत्न्या देवाः शुभचौदर पूजां समर्पयामि